भृङ्गी च नटनोत्कटकरिमद ग्राही स्फुरन्माधव आह्लादो नादयुतो मघासितवपु पञ्चेषुणाच्चाधृतः सत्पक्षसुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छता कर्मठं विद्यासस्यफलोदयाय सुमन संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्झटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशेन शिखे समस्तपणिनां नेत्राकलापीनत अनुग्राही प्रणवोपदेशनिनदैः केकीतियोगीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याघर्मदिनात्ययो हरिकर गातप्रभूतानक द्वानो वारितगर्जितं दिविशतां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पवितते वृष्टिर्मयूरी शिवा यस्मिन्मुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आध्यायामि तेजसे श्रुतिपदैः वेद्याय साध्यायते वेद्यानन्दमयात्मने त्रिजगत संरक्षणोद्योगिने ध्येयाय किल योगिभिः सुरगणैः ज्ञेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतिशम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्याय आदिकुटुम्बिने मुनिमन प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकल आम्नायान्तसञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिशम्भवे नित्यं सोदरपोषणाय सकलान् उद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवत सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलत त्वं सर्वान्तर तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवक्षितिनभो व्याप्तं तमो मण्डलं भित्त्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः किं न भवसि अहो गणधरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव।